ओम श्री परमात्मने नमः अथ गीता ध्यानम् ओम पार्थाय प्रतिबोधिता भगवता नारायणेन स्वयं व्यासन ग्रथिता मुनिना ध्ये महाभारतम् अद्वैतामृतवर्षिणीं भगवतीम् अष्टादशाध्यायिनीम् अम्बत्वामनुसन् दधामि भगवद्गीते भगद्वेषिणी नमोऽस्तु ते व्यास विशालबुद्धे फुल्लारविन्दायतपत्रनेत्र येन त्वया भारततैलपूर्णः प्रज्वालितो ज्ञानमयः प्रदीपः प्रपन्न पारिजाताय तोत्रवेत्रैकपानये द्राय कृष्णाय गीतामृतदुहे नमः वसुदेवसुथं देवं कंसचानूरमर्दनं देवकी परमानन्दम् कृष्णौ वन्दे जगद्गुरुम् भीष्मद्रोणतटा जयद्रथ गान्धारनीलोत्पला शल्यग्राहवती कृपेण वहनी कर्णेन वेलाकुलाम् अश्वत्थामविकर्णघोरमकरां दुर्योधनावर्तिनी सोथीर्णा खलु पाण्डवैरनदीम्

भूयात् भूयाद्भारतपङ्गजम् कलिमलप्रध्वंसिनः श्रेयसे मूकं करोति वाचालम् पङ्गुल्लङ्घयते गिरिं यत्कृपातमहो वन्दे परमानन्दमाधवम् गीताशास्त्रमिदम् पुण्यम् य पठेत् प्रयतः पुमान विष्णु पदमवाप्नोति भयशोकादि वर्जितः गीताध्ययनशीलस्य प्राणायाम परस्य च नैव सन्ति हि पापाणि पूर्वजन्मकृतानि च मलनिर्मोचनं पुंसाम् जलस्नान दिने गीता भसी स्ना गीता सुगीता कर्तव्या किमन्ये शास्त्र विस्तर या स्वयं पद्मनाभस्य से भारतामृत सर्वस्व विष्णोर्वक्सृत गीता गंगोदक पीवा पुनर्जन्म विद्यते सर्वोपनिषद गाव दोग्धा गोपाल नंदन पार्थ वत्सुधीर्भोक्ता एकं शास्त्रकी पुत्र गीतम् एको देवो देवकी पुत्र एव एको मन्त्रस्तस्य नामानि यानि कर्माप्येखन् तस्य देवस्य सेवा शान्ताकारम् भुजगशयनं पद्मनाभं सुरेशं विश्वाधारं गगनसदृशं मेघवर्ण शुभांगं लक्ष्मीकांथ कमल नयन योगिभर्द्यान गम्यम वे विष्णुवयहरम सर्वोकनाथ यं ब्रमा स्तुन्वन्ति सुन्मति दिव्य वेधयि साङ्गपदक्रमोपनिषदैः गायन्ति यं सामगाः ध्यानावस्थिततद्गतेन मनसा पश्यन्ति यै योगिनः यस्यान्थन्न विदुसुरासुरगणाः देवाय तस्मै नमः